ओम श्री परमात्मने नमः। श्रीमद्भागवतम सप्तम स्कंधे अथैकादशो अध्याय। श्रीशुकुवाच श्रुत्वेहितं साधु सभाजितं महत्तमागण्य उरुक्रमात्मनः युधिष्ठिरो दैत्यपतिर्मुदा युतः पप्रच्छ भूयस्तनयं स्वयंभुवः। युधिष्ठिर उवाच भगवत्श्रोतुमिच्छामि नृणां धर्मं सनातनं वर्णाश्रमाचारयुतं यत् पुमान् विन्दते परं भवान् प्रजापतिः साक्षादात्मजा परमेष्ठिना सुतानां सम्मतो ब्रह्मस्तपो योगसमाधिभिः। नारायण परा विप्रा धर्मं गुह्यं परं विदो करुणा साधवा शान्तास्त्वद्विधान तथा परे। नारदुवाच नत्वा भगवते अजाय लोकानां धर्महेतवे वक्ष्ये सनातनं धर्मं नारायणमुखाच्छ्रुतं योऽवतीर्यात्मनो वंशेन दाक्षायण्यां तु धर्मता। लोकानां स्वस्ते अध्यास्ते तपोवदरिकाश्रमे धर्ममूलं हि भगवान् सर्ववेदमयो हरिः स्मृतं च तद्विदां राजन्नेन चात्मा प्रसीदति। सत्यं दया तपः शौचं तितिक्षेक्षा समोदमः अहिंसा ब्रह्मचर्यं च त्यागा स्वाध्यायार्जवं सन्तोषा समदृक्सेवा ग्राम्यो परमः शनैः निरां विपरेक्षां मौनम् आत्मविमर्शनम् अन्यादादेशं विभागो भूतेभ्यस्य यथार्थतः ते स्वात्मदेवता बुद्धिः सुतरां नृषुपाण्डवः। श्रवणं कीर्तनं चास्य स्मरणं महतां गतेः सेवेज्यावन् नतिर्दास्यं सख्यम् आत्मसमर्पणं निरामयं परो धर्मः सर्वेषां समुदाहृतः। त्रिसंलक्षणवान् राजन् सर्वात्मा येन तुष्यति संस्कारया यद्विच्छिन्ना सदिजो वजो जगादयम् इज्याध्ययनदानानि विहितानि द्विजन्मनां जन्मकर्मावदातानां क्रियाश्यामाश्रमचोदिताः विप्रस्याध्ययनादीनि षडन्यस्याप्रतिग्रह राज्ञो वृत्ति प्रजा गोप्तुर्विप्रादवा करादिभिः वैश्यस्तु वार्तावृत्तिश्च नित्यं ब्रह्मकुलानुगा शूद्रस्य द्विजशुश्रूषा वृत्तिश्च स्वामिनो भवेत् वार्ता विचित्रशालीनया वारुशिलोक्षणम् विप्रवृत्तिश्चतुर्धेयं श्रेयसीशोत्तरोत्तरा जघन्यो नोत्तमा वृत्तिं मनापदि भजेन्नरा ऋते राजन्यमापत्सु सर्वेषामपि सर्वशः ऋतामृताभ्यां जीवेत मृतेन प्रमतेन वा ऋतामृताभ्यां जीवेत मृतेन प्रमतेन वा सत्यानृताभ्यां जीवेत न स्ववृत्त्या कथञ्चन ऋतं मोक्षशीलं प्रोक्तम् अमृतं यदयाचितं मृतं तु नित्याञ्चा स्यात् प्रमृतं कृष्णस्मृतं सत्यानृतं तु वाणिज्यं स्ववृत्तिर्नीचसेवनं वर्जयेत् तां सदा विप्रो राजन्यस्य जुगुप्सितां सर्ववेदमयो विप्रः सर्वदेवमयो नृपः समोदमस्तपः शौचं सन्तोषः शान्तिरार्जवम् ज्ञानं दयाच्युतात्मत्वं सत्यं च ब्रह्मलक्षणं शौर्यं वीर्यं धृतिस्तेजस्त्यागा आत्मजया क्षमा ब्रह्मण्यता प्रसादस्य रक्षां च क्षत्रलक्षणं देवगुरुच्युते भक्तिस्त्रिवर्गपरिपोषणम् आस्तिक्यम् उद्यमो नित्यं नैपुण्यं वैश्यलक्षणं
शूद्रस्य सन्नति शौचं सेवा स्वामिन्यमायया अमन्त्रयज्ञो हस्तेयं सत्यं गो विप्ररक्षणं स्त्रीणां च पतिदेवानां तक्षुषुषानुकूलता तद्बन्धुसनुवृत्तिश्च नित्यं तद्व्रतधारणं समार्जनोपलेपाभ्यां ग्रहमण्डलवर्तनैः स्वयं चामण्डिता नित्यं परिमृष्टपरीक्षिता कामैरुच्चावचैः साध्वैः प्रश्रयेण दमेन च वाक्यैः सत्यैः प्रियैः प्रेम्णा काले काले भजेत् पतिम् सन्तुष्टा लोलुपा दक्षा धर्मज्ञा प्रियसत्यवाक् अप्रमत्ता शुचिस्निग्धा पति त्वपतितं भजेत् या पतिं हरिभावेन भजेच् श्रीरिव तत्परा हर्यात्मना हरिर्लोके पत्या श्रीरिव मोदते वृत्तिसङ्करजातीनां तत्कुलकृता भवेत् अचौराणां पापानाम् अन्त्यजान्ते अवसायिनां प्रायासभावभीतो नृणां धर्मो युगे युगे वेददृग्भीस्मृतो राजन् प्रेते चेह च सर्वकृत वृत्त्या स्वभावकृत्या वर्तमानः स्वकर्मकृत हित्वा स्वभावजं कर्मं शनैः निर्गुणतां यात् उप्यमानं मुहुक्षेत्रं स्वयं निर्वीर्यतां यात् न कल्पते पुनः सूत्यै बीजं च नश्यति एवं कामाशयं चित्तं कामानामतिसेवया विरज्येत यथा राजन्नाग्निवत् कामबिन्दुभिः यस्य यल्लक्षणं प्रोक्तं पुंसो वर्णाभिव्यञ्जकं यदन्यत्रापि दृश्येत तत् तेनैव विनिर्दिशेत इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे सदाचारनिर्णयो नाम एकादशोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। अथ द्वादशोऽध्यायः। नारद उवाच ब्रह्मचारी गुरुकुले वसन्दान्तो गुरुर्हितम् आचरन्दासमुन्नीचो गुरौ सुदृढसौहृदः सायं प्रातरुपासीत गुरुर्वन्यक अर्कसुरोत्तमान् उभे सन्देश यद्वाग जपन ब्रह्म समाहिता छन्दासधीत गुरोराहुतेश्चेत सुयन्त्रिता उपक्रमे अवसाने च चरणौ शिरसा नमेत मेखलाजिनवांसांसि जट्टादण्डकमण्डलून् बिभ्रयादुपवीतं च दर्भपाणिर्यथोदितं सायं प्रातः सरेद्भैक्षं गुरुवे तन्निवेदयेत् भुञ्जीतं यदनुज्ञातो नो चेदुपवसेत् क्वचित् सुशीलो मितभुग्दक्षा श्रद्धा नो जितेन्द्रिया यावदर्थं व्यवहरेत् स्त्रीषु स्त्रीसे निर्जितेषु च वर्जयेत् प्रमदागाथो गाथां गृहस्थो बृहद्व्रता इन्द्रियाणि प्रमाथानि हरन्त्यपि यतेर्मना केशप्रसादनोर्मरदस्नपनाभ्यञ्जनादिकं गुरुस्त्रीभिर्युवतीभिर्कारेणात्मनो युवा नन्वग्निर्प्रमदा नामं घृतकुम्भसमः पुमान् सुतामपि रहो जह्यादन्यदा यावदर्थकृत कल्पयित्वात्मनः यावदाभासदमिदमीश्वरः द्वैतं तामन्विरमेत ततो ह्यस्य विपर्यया एतत्सर्वं गृहस्थस्य समाम्नातं यतेरपि गुरुर्वृत्तिर्विकल्पेन गृहस्थस्य तुर्गामिनः अञ्जनाभ्यञ्जनोर्मदस्त्रयवलेखामिसम्मधु स्रगन्धलेपालङ्कारांस्त्यजेयुर्वे धृतिपताः गुरुकुले द्विजो अधीत्यावबुध्य च त्रयीं साङ्गोपनिषदं यावदर्थं यथाबलं दत्त्वा वरमनुज्ञातो गुरुः काम यदीश्वरः गृहं वनं वा प्रविशेत् प्रव्रजेत् तत्र वा वसेत् अग्नौ गुरावात्मानि च सर्वभूतेष्वधोक्षजम् भूतैः स्वधामभिः पश्येत् प्रविष्टं प्रविष्टवत् एवं विधो ब्रह्मचारी वानप्रस्थो यतिर्गृही चरणविदितविज्ञानापनं ब्रह्मादिगच्छति वानप्रस्थस्य वक्ष्यामि नियमान्यमुनिसम्मतान् यान्नातिष्ठन् मुनिर्गच्छेदृशि लोकं इहाञ्जसा
न कृष्टपच्यं स्नीयादकृष्टं चाप्यकालता अग्निपक्कं वथामं वा अर्कपक्कम् उदाहरेत् वनस्यरूपुराडाशा निर्वपेत कालचोदितान् लब्धे नवे नवीनन्यादे पुराणं तु परित्यजेत् अग्न्यर्थम् एव शरणम् ऊर्जं वार्धिकन्दरां श्रयेत हिमवाव्य अग्निर्वर्षार्कात् पशाट्स्वं केसरोमन्नखस्रंस्मलानि जटिलो दधत् कमण्डलजिने दण्डवल्कलाग्निर्परिच्छेदान् चरेद् वने द्वादशाब्दानष्टौ वा चरतुरो मुनिः द्वावेकं वा यथा बुद्धिर्न विप्यदेत कृच्छ्रतः यदा कल्पः स्वक्रियायां व्याधिर्जरयाथवा आनिवीक्षिक्यां वा विद्यायां कुर्यादनशनादिकम् आत्मन्यग्निने समारोप्य सन्न्यस्याहमात्मत्तां कारणेषु नशेत् सम्यक् सङ्घातं तु यथा रता खेखानि वायो निःश्वातास्तेजस्युष्माणमात्मवान् अपस्वस्रकश्लेष्म पूयानि चितौ शेषं यथोद्भवं वाचमग्नो सव्यक्तव्यामिन्द्रे शिल्पं करावपि पदानि गत्या वयसि प्रत्योपस्थं प्रजापतो मृत्योपायुं विसर्गं च यथास्थानं विनिर्दिशेत् दिक्षु श्रोतं सनादेन स्पर्शं मध्यात्मनि त्वचं रूपाणि चक्षुषा राजन् ज्योतिषभिनिवेशयेत् अप्सु प्रचेतसां जीवां घ्राणं चितौ निषेत् मनोरथश्चन्द्रे बुद्धिं बुद्धे कवौ परे कर्माढ्यात्मना रुद्रे यदहं ममता क्रिया सत्त्वेन चित्तं चेतग्रे गुणैर्वैर्कारिकं परे अप्सु क्षितिमपो ज्योतिष्यदो वायो नभ्यस्यमुं कूटस्थे तञ्च महति तद्व्यक्ते अक्षरश तत् इति अक्षरतयात्मानं चिन्मात्रम् अवेशितं ज्ञात्वा द्वयोवत् विरमेद दग्धयो निरिवानलः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे सदाचारनिर्णयो नाम 12वाध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ त्रयोदशोऽध्यायः। नारद उवाच कल्पस्त्वयं परिव्रज्य देहमात्रावशेषितः ग्रामैकरात्रविधिना निरपेक्षश्चरेन्महीं बिभ्रियाद यद्यसौ वासः कोऽपि नाच्छादनं परं त्यक्तं न दण्डलिङ्गादेरन्यत् किञ्चिद् नापदे एकम् एव चरेद् विचुरात्मा रामो नपाश्रया सर्वभूतक्षुशान्तो नारायणपरायणः पश्येदात्मन्यदो विश्वं परेशदसतोऽव्यये आत्मानं च परं ब्रह्म सर्वत्र सदसन्मये सुप्तप्रबोधयो सन्धावात्मनो गतिमात्मदृक् पश्य बन्धं च मोक्षं च मायामात्रं न वस्तुतः नाभिनन्देत ध्रुवं मृत्युं ध्रुवं वास्य जीवितं कालं परं प्रतीक्षेत भूतानां प्रभवाभ्यहं नासशास्त्रेषु सज्जेत नोपजीवेत जीविकां वादवादांस्तजेत तर्कान् पक्षं कञ्चन संश्रयेत् न शिष्याननुबध्नीत ग्रन्थानैवाभ्यसेद् बहून् न व्याख्याम् उपयुज्यितं नारम्भानारभेत् क्वचित् नायते राश्रमः प्रायोर्धर्महेतुर्महात्मना शान्तस्य समशिचित्तस्य बिभ्रियादुत्वा त्यजेत् अव्यक्तलिङ्गो व्यक्तार्थो मनीष्य उन्मत्तबालवत् कविमूर्खवदात्मानं स दृष्ट्वा दर्शयेन्नृणाम् अत्राप्युदहारन्तीमम् इतिहासं पुरातनं प्रह्लादस्य च संवादं मुनेराजगरस्य च तं शयानं धरोपस्थे कावेर्यां सह्यसानुनि
रजस्वैलस्तनुर्देशे निर्गूढामलतेजसं ददर्श लोकान् विचरन् लोकान् तत्त्वविवित्सया व्रतौ अमात्मे कतिपये प्रह्लादो भगवत्प्रिया कर्मणा कृतिर्भिर्वाचा लिङ्गैर्वर्णाश्रमादिभिः न विदन्ति जनायम् वैश्यो असावेति न वेति च तं नत्वा भर्ष विधिवत् पादयो शिरसा स्पृशन् विवित्तसुहृदमप्राचीन् महाभागवतोऽसुरा बिभर्षि कायं पीवानं सोद्यमो भोगवान् यथा वित्तं चैवोद्यममतां भोगो वित्तवत्तामिहि भोगिनां खलु देहोऽयं भीत्वा भवति नान्यथा नाते शयानस्य निरुद्यमस्य ब्रह्मन् तुहार्थो यतेव भोगा अभोगिनोऽयं तो विप्रदेयः पीत्वा यदस्त्वदनक्षमं चेत् कविः कल्पो निपुणदृक् चित्रप्रियकथः समालोकस्य कुर्वता कर्म शेषे तद्वीक्षितावपि वा नारदुवाच साइत्थं दैत्यपतिना परिपृष्टो महामुनिः स्मयमानस्तमभ्याः तद्वागमृतयन्त्रितः ब्राह्मणोवाच वेदेदमसुरश्रेष्ठ भवान् नन्वारसम्मता इहो परमयो नृणां पदान्यध्यात्मचक्षुषा यस्य नारायणो देवो भगवान् हृद्गतः सदा भक्त्या केवलज्ञानं धुनोति ध्वान्तमर्कवत् अथापि ब्रूमहे प्रश्नांस्तव राजन् यथा श्रुतं संभावानि यो हि भवानात्मना शुद्धिमीक्षितां तृष्णया भववाहिन्या योग्यै कामैर्पूरया कर्माणि कार्यमाणोऽहं नानायोनिषु योजितः यदृच्छया लोकमिमं प्रापितः कर्मभिर्भ्रमन् स्वर्गापवर्गयोर्द्वारं तिरस्यां पुनरस्य च अत्रापि दम्पतीनां च सुखायान्यापनुक्तये कर्माणि कुर्वतां दृष्ट्वा निर्वृतोऽस्मि पर्ययम् सुखं स्यात्मनोरूपं सर्वेहोपरिस्तिस्तुना मनामन् स्पर्शजान् दृष्ट्वा भोगान् स्वप्यस्यामि संविशन् इत्येतदात्मानं स्वार्थं सन्तं विस्मृत्य वै पुमान् विचित्रां सती द्वैते घोरामाप्नोति संसृतिं जलं तदुद्भवश्छन्नं हित्वा गोजलकाम्यया मृगतृष्णाम् उपाधावेत् यथान्यत्रार्थदृक्स्वतः देहादिभिर्दैर्वतन्त्रैरात्मना सुखमीयता दुःखात्ययं चानीशस्य क्रियामुखा कृता आध्यात्मिकादिभिर्दुःखैर्विमुक्तस्य कर्हिचित् मर्त्यस्य कृक्षोपनतैरर्थे कामै क्रियते किम् पश्यामो धनिनां क्लेशं लुब्धानां जितात्मनां भयादलब्धनिद्राणां सर्वतो अभिविशङ्किनां राजतश्चोरतः शत्रो स्वजनात् पशुपक्षिता अर्थिभ्यः कालतः स्वस्मा नित्यं प्राणार्थवद्वयं शोकमोह भयक्रोध रागक्लैब्यश्रमाद्रया यन्मूलास्यो नृणाजय्याति स्पृहां प्राणार्थयोर्बुधा मधुकार महासरभो लोके अस्मिन्नो गुरुत्तमो वैराग्यं परितोषं च प्राप्ता यच्चिक्षया वयम् विरागः सर्वकामेभ्यः शिक्षितो मे मधुव्रतात् दीक्षाप्तं मधुवदं वित्तं हत्वाप्यन्यो हरेत् पतिम् अनीहा परितुष्टात्मा यदृक्षोपनदातादहं नो चेक्षये बहवानि महाहीरिव सत्त्ववान् क्वचिदल्पं क्वचिद् भूरि मुञ्जेयन्नं स्वाद्वा क्वचिद् भूरि गुणोपेतं गुणहीनमुत्क्वचित् तृद्वयोपाहृतं क्वापि कदाचिन्मानवर्जितं भुञ्जे भूकत्वात् कस्मिंश्चिद् दिवां नक्तं विरच्छया सौमं दुकूलमजनं चीरं वल्कलमेव वा वसे अन्यदपि सम्प्राप्तं दुष्टभुक्तुष्टधीरहं क्वचिच्छेदरोपस्थे तृणपूर्णास्म भस्मशो क्वचित् प्रासादपर्यङ्के कसिपौ वा परीक्षया क्वचित् स्नातो अनुलिप्ताङ्गा सुवासास्त्रवलङ्कृता रथे भास्वैश्चर्ये क्वापि दिग्वासाग्रहवद्विभो
नाहं निन्दे न च स्तौमि स्वभावविषमं जनम् एतेषां श्रेयासासेवतैकात्म्यं महात्मनि विकल्पं जुह्याचित्तो तां मनस्यर्थे विभ्रमे मनोवैकारिके हुत्वा तन्मायां जुहोत्यनु आत्मानुभूतौ तां मायां जुहुयात् सत्यङ्गृतमुनिः ततो निरीहो विरमेत स्वानुभूत्वात्मनि स्थिता स्वात्मवृत्त्यं मयेत्थं ते सुगुप्तमपि वर्णितं पिपेतं लोकशास्त्राभ्यां भवान् हि भगवत्परा नारदुवाच धर्मं पारमहंस्यं वै मुने श्रुत्वा सुरेश्वरा पूजयित्वा ततः प्रीत्य आमन्त्र्य प्रययौ गृहम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे यतीर्थ्रमे त्रयोदशोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। अथ चतुर्दशोऽध्यायः। युधिष्ठिरुवाच गृहस्थे तां पदवीं विधिनां येन चाञ्जसा याति देवर्षे ब्रूहि मादृशो गृहमूढधी। नारदुवाच गृहेषु स्थितो राजन् क्रिया कुर्वन्नुरहोचिता वासुदेवार्पणं साक्षादुपासीत महामुनिं शृण्वन् भगवतोऽभीक्षणम् अवतारकथामृतं श्रद्धानो यथा कालम् उपशान्तजनावृता सत्सङ्गाक्षणकैः सङ्गम् आत्मजायात्मजादिषु विमुच्येन मुच्यमानेषु स्वयं स्वप्नवदुत्थितः यावदर्थम् उपासीनो देहे गेहे च पंडितः विरक्तो रक्तवत् तत्र निर्लोके नरता निषेत ज्ञातया पितरौ पुत्रा भ्रातरा सुहृदो परे यद्वदन्ति यदीक्षन्ति चानुमोदेत निर्ममः दिव्यं भौमं चान्तरिक्षं वित्तम् अच्युतनिर्मितं तत्सर्वम् उपभुञ्जानम् एतत् कुर्यात् श्रुतो बुधः यावद्बिभ्रयेत् जठरं तावत्त्वं हि देहिनाम् अधिकं यो अभिमन्येत सस्तेनो दण्डमर्हति मृगोष्ठखरम् अर्काकु सरीसृप खगमक्षिकाः आत्मनं पुत्रवत् पश्येतैरेषामन्तरं कियत् त्रिवर्गं नातिकृच्छेण भजेत गृहमेद्यपि यथादेशं यथा कालं यावद्दैवोपपादितम् आस्वाखान्ते अवसायिभ्यः कामन् संविभजेद् यथा अपेकामात्मनो नादारां नृणां स्वग्रहो यतः जयादिदर्थं स्वप्राणान् हन्याद्वा पितरं गुरुं तस्यास्त्वं स्त्रियां जयाद्यस्तेन हजितः क्रमिवीढमभस्मनिष्ठान्तं खेदं तुच्छं कलेवरं क्व तदीयरतिर्भार्या क्वायमात्मानं पश्यति सिद्धिर्यज्ञावशिष्टार्थैकल्पेदं प्रतिमात्मना शेषेस्त्वं तजन् प्राज्ञा पदवीं महतां यात् देवान् ऋषीन् निर्भूतानि प्रीत्यैनात्मानमन्मोहं सवृत्त्या गतिवित्तेन यजेत पुरुषं पृथक् यहर्यात्मनो अधिकाराद्या सर्वाशयोर्यज्ञसम्पदा वैतानिकेन विधिना अग्निहोनादिना यजेत् न ह्यग्निमुखतोऽयं वै भगवान् सर्वयज्ञभुक् इज्येत हविषा राजन् यथा विप्रमुखे हुतये तस्माद् ब्राह्मणदेवेषु मर्त्यादिषु यथा रता तैस्तैकामैर्यजस्वैनं क्षेत्रज्ञं ब्राह्मणाननु कुर्यादापरपक्षीयं मासि प्रौष्ठपदे द्विजः श्राद्धं प्रीत्योर्यथा वित्तं तद्बन्धूनां च वित्तवान् अयने विषुवे कुर्याद्व्यतिपाक्षे दिनक्षये चन्द्रादित्योपरागे च द्वादशी श्रवणेषु च तृतीयायां शुक्लपक्षे नवम्यामथ कार्तिके चतुस्सृष्ट्वष्टकासु हेमन्ते शिशिरे तथा माघे च शीतसप्तम्या माघाराकासमागमे राकया चानुमत्या वा मासर्षाणयुतान्यपि द्वादश्यामनुराधा स्याच्छ्रवणस्त्रिया उत्तरा त्रिश्रीष्वेषुकादशी वा ससु जन्मरक्षश्रवणयोगयुक्ता एते श्रेयसा काला नृणां श्रेयो विवर्धना कुर्यात् सर्वात्मनैतेषु श्रेयोमोघं तदायुषा येषु स्नानं जपो होमो व्रतं देवद्विजार्चनं
पृथदेव नृभूतेभ्यो यद् तद् तद्यनस्वरं संस्कार कालो जायाया अपत्यस्तात्मानस्तथा प्रेतसंस्थामृतास्य कर्मण्यभियुद्धये नृप अथ देशान् प्रवक्ष्यामि धर्मादिश्रेय आवहान् स वै पुण्यतमो देशा सत्पात्रं यत्र लभ्यते बिम्बं भगवतो यत्र सर्वमेतच्चराचरं यत्र ब्राह्मणकुलं तपो विद्यादयान्वितं यत्र यत्र हरेरर्चा सदेशा श्रेयसां पदं यत्र गङ्गादयो नद्या पुराणेषु संविश्रुताः सरांसि पुष्करादीनि क्षेत्राणि अर्याश्रितान्युत कुरुक्षेत्रं गैशिरा प्रयागा पुलहाश्रमः नैमिषं फाल्गुनं सेतुं प्रभासोऽवत कुशस्थली वाराणसी मधुपुरीं पम्पां बिन्दुसरस्तथा नारायणाश्रमो नन्दा सीतारामाश्रमादयः सर्वे कुलाचलाः राजन् महेन्द्रमुलायादयः एते पुण्यतमा देशा हरेरार्चाश्रितास्ये एतान् देशान् निवेशेत श्रेयस्कामो ह्यवीक्ष्णसः धर्मो ह्यत्रेहितः पुंसां सहस्रादिफलोदयः पात्रं त्वक्तं निरुक्तं वै कैविभिः पात्रविद्यमयि हरिरेवै कुर्वी संयन्मयं वै चराचरं देवर्ष्य हर्तसु वै सत्सु तत्र ब्रह्मात्मजादिषु राजन्यदग्रपूजायां मता पात्रतयाच्युता जीवराशिभिराकीर्णम् आण्डकोशाग्निर्भो महान् तन्मूलत्वादच्युतेज्या सर्वजीवात्मतर्पणम् पुराणेन सृष्टानि नृतिर्यग्रिसदेवता सेते जीवेन रूपेण पुरुषो यशो तेषु भगवान् राजंस्तारतम्येन वर्तते तस्मात् पात्रं हि पुरुषो यावनात्मा यथेयते द्रष्टां तेषां मिथो नृणाम् अवज्ञात्मतां नृपत्रेतादिषु हरेरर्षा क्रियायै कविभिः कृता ततो वर्चायां हरि केचित् संश्रद्धाय सपरयया उपास्तापि नार्थदा पुरुषद्विषां पुरस्वेशिपि राजेन्द्रं सुपात्रं ब्राह्मणं विदु तपसा विद्यया तुष्ट्या दत्ते वेदं हरेस्तनु नन्वस्य ब्राह्मणा राजन् कृष्णस्य जगदात्मना पुनन्ता पादरशसां त्रिलोकीं दैवतं महत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे सदाचारनिर्णयो नाम चतुर्दशोऽध्यायः। बोले वृंदावन बिहारी लाल की जय। अथ पंचदशोऽध्यायः। नारद उवाच कर्मनिष्ठा द्विजा केचित् तपोनिष्ठा नृपा परे स्वाध्यायन्ते प्रवचने ये केचित् ज्ञानयोगयो ज्ञाननिष्ठाय देयानि कव्यान्यान्यन्त्यमीक्षिता दैवी च तद्भावे स्यादितरेभ्यो यथारता दौ देवे प्रीतिकारे त्रीनेकैकम् उभयत्र वा भोजेत् सुसमृद्धोऽपि श्राद्धे कुर्वान् विस्तरं देशकालोचितरीत्या द्रव्यपार्थारणानि च सम्यक् भवन्ति नयताति विस्तरात् स्वजनार्पणात् देशे काले च सम्प्राप्ते मुन्यन्नं हरिदैवतं श्रद्धया विद्युत्पात्रेणस्तं कामदुःक्षयं देवर्षि प्रतिभूतेभ्यः आत्मने स्वजनाय च अन्नं संविभजन् पश्येत सर्वं तत्पुरुषात्मकं न दद्यादामिषं श्राद्धे न चाद्यादधर्मतत्त्ववित् मुन्यन्नैः सात्परा प्रीतिर्यथा न पशुहिंसया नैतादृशी परो धर्मो नृणां सद्धर्मैक्षितां न्यासो दण्डस्य भूतेषु मनोवाक्यायजयस्या एके कर्ममया न यज्ञान् ज्ञानिनो यज्ञवित्तमा आत्मसंयमनेनिह जुह्यति ज्ञानदीपिते द्रव्ययज्ञैर्यक्ष्यमाणं दृष्ट्वा भूतानि बिभ्यति ये समाकर्णोऽन्यास्तज्गो ह्यसूत्रविद्वम् तस्माद् दैवो वन्येन मुन्यन्नेनापि धर्मवित् सन्तुष्टो अहरा कुर्वान् नित्यं नैमित्तिकी क्रिया विधर्मा परधर्मस्य आभास उपमाशला अधर्मशाखा पञ्चेमा धर्मज्ञो अधर्मं त्यजेत् धर्मबाधो विधर्मा स्यात् परधर्मोऽन्यचोदिता उपधर्मस्तु पाखण्डो दम्भो वा शब्दविक्षला
यस्त्विक्षया गता पुंभिरावासो ह्याश्रमात् पृथक् स्वभावो विहितो धर्म कस्य निष्ठा प्रशान्तये धर्मार्थमपि निहित यात्रार्थं वा धनुधनम् अनिहानिहमानस्य महाहेरिव वृत्तिदा सन्तुष्टस्य निरीहस्य स्वात्मा रामस्य यत्सुखं कुतस्तत्कामलोभेन धावतोऽर्थेया दिशा सदा सन्तुष्टमनसा सर्वा सुखमया दिशा शर्कराकण्टकादिभ्यो यथोपानपदा शिवं सन्तुष्टा केन वा राजन् वर्तेतापि वारिणा औपस्थ्यजव्यकार्पुण्ड्याद्गृहपालायते जना असन्तुष्टस्य विप्रस्य तेजो विद्या तपो यशा स्रवन्तीन्द्रिये लौल्येन ज्ञानं चैवावकीर्यते कामस्यान्तं चक्षुर्त्रिविङ्ग्या क्रोधस्यैतत्फलोदयात् जनो याति न लोभस्य जित्वा भुक्ता दिशो भुवा पण्डिता बहवो राजन् बहुज्ञा संशयक्षिता सदसस्पतयोऽप्येके असन्तोषात् पतन्त्यथा असङ्कल्पाजयेत कामं क्रोधं कामविवर्जनात् अर्थानर्थेक्षयः लोभं भयं तत्त्वावमर्शनात् आन्वीक्षयं शोकमोहौ दम्भं महदुपासया योगान्तराय नमोनेन हिंसां कायादिनीयया कृपया भूतजं दुःखं दैवं जैवात् समाधिना आत्मजं योगवीर्येण निन्द्रा सत्यनिषेवया रजस्तमस्व सत्त्वेन सत्तं चोपशमेन च एतत् सर्वं गुरो भक्त्या पुरुषो ह्यञ्जसा जयेत् यस्य साक्षात् भगवती ज्ञानदीपप्रदे गुरौ मर्त्या सद्ये श्रुतं तस्य सर्वं कुञ्जरशौचवत् एष वै भगवान् साक्षात् प्रधानपुरुषेश्वरः योगेश्वरैर्विमृग्याग्निर्लोकोऽयं मन्यते नरम् षड्वर्गसंयमकान्ता सर्वा नियमचोदना तदन्ता यदि नो योगा नावयेयुश्रमावहा यथा वार्तादयो ह्यर्था योगस्यार्थं न बिभ्रति अनर्थाय भवेयुस्ते पूर्वमिष्टं तथा सता यश्चित्तविजये यत्र स्यानिङ्गसङ्गोपरिग्रहा एको विविक्तशरणो भिक्षामितासनः देशे शुचौ समे राजन् संस्थाप्यासनमात्मना स्थिरं समं सुखं तस्मिन्नासीतर्ज्वगोमिति प्राणापानौ सन्निरुध्यात् पूरकुम्भकरे च कैयावन् मनस्तजेत कामान् स्वनासाग्रनिरीक्षणा यतो निसरति मनः कामहतं भ्रमत् ततस्ततः उपाहृत्य हृदये रुक्षानक्षरनर्बुधा एवम् अभ्यसतश्चित्तं कालेनाल्पपीयसायते अनिशं तस्य निर्माणं यान्दनिन्धनमहिनिवत् कामादिभिर्नावृद्धं प्राशान्ताखिलवृत्तियत् चित्तं ब्रह्मसुखस्पृष्टं नैवोत्तिष्ठेन कदाचित् यः प्रविज्य गृहात् पूर्वं त्रिवर्गापनात् पुनः यदि सेवेत् तान् भिक्षु सैवैवान्त्यास्य पत्रपः यै स्वदेहः स्मृतो नात्मा मर्त्यो विक्रमी भस्मसात् न त एनमात्मसात् कृत्वा श्लाघयन्ति सत्तमा गृहस्थस्य क्रियात्यागो व्रतत्यागो वटोरपि तपिस्वनो ग्रामसेवा भिक्षोरिन्द्रियलोलता आश्रमापसदाहेते खल्वाश्रमं विडम्बका देवमाया विमूढांस्तानुपेक्षेतानुकम्पया आत्मनं चेद्विजानीयात् परं ज्ञानधुताशया किमीक्षन् कस्य वा हेतोर्देहं पुष्णाति लम्पटा आहु शरीरं रथमिन्द्रियाणि हयानभीषून्मना इन्द्रियेशं वर्तमानि मात्रादिषणां च सूतं सत्तं बृहद्बन्धुरमीश सृष्टम् अक्षं दशप्राणं धर्मधर्मौ चक्रे विमानं रथिनं जीवं धनुर्हितस्य प्रणवं पठन्ति सरं तु जीवं परमेव लक्ष्यं रागो द्वेषस्य लोभस्य शोकमोहो भयं मदः मनोमानो असूया च माया हिंसा च मत्सरः रजा प्रमादा क्षुन्निद्रा सत्रवस्तेव मादयः रजस्तमा प्रकृतयः सत्त्वप्रकृतयः क्वचित्
यामनृकाय रथमात्मं वसोपकल्पं धत्ते गरिष्ठशरणार्चनया निशातं ज्ञानासीमच्युतबलो ददस्तस्त्रशत्रुस्वराजतुष्टम् उपशान्तिदं विजह्यात् नो चेत् प्रमत्तमसदिनिन्द्रियवाजिसूता नोत्योत्पथं विषयदशसु निक्षिपन्ति तेदस्यवः सहैसूतमं तमो वन्दे संसारकूपकुरु मृत्युभये क्षिपन्ति प्रवृत्तिं च निवृत्तिं च द्विविधं कर्मं वैदिकम् आवर्तेन प्रवृत्तेन निर्वृत्तेनाश्रितेऽमृतं स्त्रं द्रव्यमयं काम्यम् अग्निहोत्रादिशान्तिदं दर्शस्य पूर्णमासस्य चातुर्मास्यं पशुसुता एतदिष्टं प्रवृत्त्याख्यं हुतं प्रहुतम् एव च पूर्तं सुरालयारामं कूपाजीवादिलक्षणं द्रव्यसूक्ष्मविपाकस्य धूमो रात्रिरपक्षया अयनं दक्षिणं सोमो दर्शोषधिविरुधा अन्नं रेते इत्युक्ष्मेन पितृयानं पुनर्भवः एकैकस्येनानुपूर्वं भूत्वा भूतेव जायते निशे एकादिस्मसानान्तैः संस्कारैः संस्कृतो द्विजः इन्द्रियेषु क्रियाय ज्ञानदीपेषु जुह्यति इन्द्रियाणि मनस्योर्मं वाचि वैकारिकं मनः वाचं वर्णसमान्वाये तमोङ्कारेश्वरेण चेत् ओङ्कारं बिन्दौ नादे तं तु प्राणे महत्यौमम् अग्निः सूर्यो दिवा प्राणः शुक्लो राकोत्तरं स्वराट् विश्वस्य तेजसा प्रागस्तुर्यात्मा समन्वयात् देवयानमिदं प्राहुर्भूत्वा भूत्वानुपूर्वशः आत्मयाजुग उपशान्तात्मा ह्यात्मस्थो न निवर्तते जयते पितृदेवानामनयने वेदनिर्मिते शास्त्रेण चक्षुषा वेदजनस्थोऽपि न मुह्यति आदावन्ते जनानां सद्बहिरन्तं परावरं ज्ञानं गेयं वचो वाच्यं तमो ज्योतिस्त्वयं स्वयम् आबाधितोऽपि हाभासो यथा वस्तुतया स्मृता दुर्घटवादेन्द्रियकं तद्व्यर्थं विकल्पितं चित्त्यादीनां ह्यार्थानं छाया न कतिमापि न संघातो विकारोऽपि न पृथङ्गान्वितो मृषा धातवो अवयववित्वाक्ष तन्मात्रा वयवैर्विना न स्युर्सत्यवयविन्यसन्य अवयो अन्तता स्यात् सादृश्य भ्रमस्तावद्विकल्पे सति वस्तुना जाग्रस्त्वापो यथा स्वप्ने यथा विधिनिषेधता भावाद्वैतं क्रियाद्वैतं द्रव्याद्वैतं तथात्मना वर्तयन् स्वानुभूतेः त्रीन् स्वाप्तान्धुनुते मुनि कार्यकारणवस्त्वैक्यं वर्षनं पटतन्तुवत् अवस्तुत्वाद्विकल्पस्य भावाद्वैतं तदुच्यते यद्ब्रह्मणि परे साक्षात् सर्वकर्मसमर्पणं मनोवाक्तानुभीपार्थं क्रियाद्वैतं तदुच्यते आत्मजाया सुतादीनां अन्येषां सर्वदेहिनां यत् स्वार्थकामयोरैक्यं द्रव्याद्वैतं तदुच्यते यद् यस्य वा निषिद्धं स्याद् येन यत्र यतो नृप सा तेनेहेत कर्माणि नरो नान्यैर्नापदि एतैरन्यस्य भेदोक्तैर्वर्तमानः स्वकर्मभिः गृहेऽप्यस्य गतिं यायाद् राजन् तद्भक्तिमान् नरा यथा हि यूयं नृपदेव दुस्त्यजादापद गणादुत्तरात्मना प्रभो यत्पादपङ्केरो सेवया भवान्नाहर्षीन् निर्जिते दिग्गजः कृतून् अहं पुरा भवं कश्चित् गन्धर्वम् उपबर्हणः नाम्नातीते महाकल्पे गन्धर्वाणां सुसम्मता रूपपेशलमाधुर्यं सौगन्ध्यप्रियदर्शना स्त्रीणां प्रियतमो नित्यं मत्तस्तु पुरुलम्पटा एकदा देवसत्रे तु गन्धर्वाप्सरसां गणा
अपहूता विश्वसृभिर्हरिर्गाथोपगायने अहं च गायंस्तद्विद्वान् स्त्रीभिः परिवृतो गता ज्ञात्वा विश्वसृजन् तन्मे हेलनं से पुरोजसा याहि त्वं शूद्रतामासु नष्टश्रीकृतहेलना तावदास्यामहं जग्ने तत्रापि ब्रह्मवादिनां शुश्रूषयानुषङ्गेण प्राप्तोऽहं ब्रह्मपुत्रतां धर्मस्ते गृहं विधियो वर्णितः पापनाशनः गृहस्थो येन पदवीम् अञ्जसा न्यासिनां यात् योऽयं निर्लोके बत भूरिभागा लोकं पुनाना मुनियोऽभियन्ति येषां ग्रहाणावसतीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गं स वा अयं ब्रह्म महद्विमृग्यं कैवल्यनिर्वाणसुखानुभूतिः प्रियः सुहृद्वः खलु मातुलेयम् आत्मारणीयो विधिकृद्गुरुस्य न यस्य साक्षात् भवपद्मजाद्विरूपं धिया वस्तु तयोपवर्णितं मौनेन भक्त्योपशमेन पूजितः प्रसीदतामेष सान्त्वतां पतिं श्रीशुकुवाच इति देवर्षिणा प्रोक्तं निशम्य भरतर्षभा पूजयामास सुप्रीता कृष्णं च प्रेमविह्वला कृष्णपार्था उपामन्त्रपूजिता प्रयो मुनिः श्रुत्वा कृष्णं परं ब्रह्म पार्थं परं विस्मिता इति दाक्षायणीनां ते पृथग्वंशां प्रकीर्तिता देवासुरमनुष्याद्या लोका यत्र चराचराः इति श्रीमद्भागवते महापुराणे वैशाखिक्यामष्टादशसहस्रां पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते युधिष्ठिरनारदसंवादे सदाचारनिर्णयो नाम पंचदशोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। इति सप्तमस्कन्धः। हरि ओम तत्सत्। हरि ओम तत्सत्। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणम् अष्टमस्कन्धः अथ प्रथमोऽध्यायः। राजोवाच स्वायाम्भुवस्यैव गुरुर्वंशो विस्तराच्छ्रुता यत्र विश्वस्रजां सर्वो मनुनन्यावदस्यना यत्र यत्र हरिर्जन्म कर्माणि च महीयसा गणन्ति कवयो ब्रह्मस्थानि नो वद शृण्वताम् यदस्मिन्नन्तरे ब्रह्म भगवान् विश्वभावनः कृतवान् कुरुते कर्ता ह्यतीते अनागते यद्यवा। ऋषिरुवाच मनवो अस्मिन् व्यतीतातः षटे कल्पे स्वयंभुवादयः आदस्ते कथितो यत्र देवादीनां च संभवा आकुत्या देवहूत्यां च दुहित्रोस्तस्य वै मनो धर्मज्ञानोपदेशार्थं भगवान् पुत्रतां गता कृतं पुरा भागवतः कपिलस्यानुवर्णितम् आख्यास्मे भगवान् यज्ञो यच्चकार कुरुद्वः विरक्ता कामभोगेषु शतरूपापति प्रभु विसृज्य राज्यं तपसे सभार्यो वनमाविशत् सुनन्दायां वर्षशतं पदैकेन भुवं स्पृशन् तप्तमानस्ततो घोरम् इदं मन्वाह भारतमनुरुवाच येन चेतयते विश्वं विश्वं चेतयते नयम् यो जागर्ति शयाने अस्मिन्नायं तं वेद वेदसः आत्मा वासमिदं विश्वं यत्किञ्चित् जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा माग्रदः कश्चिद्वनं यं न पश्यन्ति पश्यन्तं चक्षुर्यस्य न रिष्यति तं भूतनिलयं देवं सुपर्णम् उपधावत् न यस्याद्यन्तो मध्यं च स्वपरो नान्तरं बहिः विश्वस्यामुनि यद्यस्मादं विश्वं च तद्रितं महत् स विश्वकाया पुरोहतो ईशा सत्यं स्वयं ज्योतिरजः पुराणा दत्ते स जन्मात्मजयात्मशक्त्या तां वेद्य योदस्य निरीहास्ते अथाग्रे ऋषया कर्माणि हन्ते कर्म हेतवे इहमानो हि पुरुषा प्रायोनि
तमिहां प्रपद्यते। ईहते भगवानीशो न हि तत्र विसञ्जते। आत्मलाभेन पूर्णार्थो नावसीदन्ति येन तमीहमानं निरहङ्कृतं बुधं निराशिसं पूर्णमनन्यचोदितं। नृसिंशयन्तं निजवर्त्मसंस्थितं प्रभुं प्रपद्ये अखिलधर्मभावनं। श्रीशुकुवाच इति मन्त्रोपनिषदं व्याहरन्तं समाहितं। दृष्ट्वा सुरा यातुधाना जगद्भुमभ्यद्रमुन् क्षुधा। तांस्तथावसितान् वीक्ष्य यज्ञा सर्वगतो हरिः। यामहि परिवृतो देवैर्हत्वा शासत त्रिविष्टपम्। स्वारोचिषो द्वितीयस्तु मनुरग्निसुतोऽभवत्। द्युमत्सुषेणरुचिस्मत्प्रमुखास्तस्य चात्मजाः। तत्रेन्द्रो रोचनस्त्वासीद् देवांश तुषितादयः। ऊर्जस्तम्भादयः सप्त ऋषयो ब्रह्मवादिना। ऋषेस्तु वेदशिरसस्तुषिता नामुपन्त्यभूत्। तस्यां यज्ञे ततो देवो विश्रुतः। अष्टाशीतिसहस्राणि मुनयो ये धृतव्रताः। अन्वशिक्षन् व्रतं तस्य कौमार ब्रह्मचारिणः। तृतीय उत्तमो नाम प्रियवृत्तसुतो मनुः। पवनासञ्जयो यज्ञहोत्राद्या तत्सुता नृप। वसिष्ठतनया सप्त ऋषयः प्रमदादयः। सत्या वेदश्रुता भद्रा देवा इन्द्रस्तु सत्यजित्। धर्मस्य सुनीतायां तु भगवान् पुरुषोत्तमः। सत्यसेन इति ख्यातो जातः सत्यव्रतैः सह। सोऽनित्यव्रतदुःखदुःशीलान् सतो यक्षराक्षसान्। भूतध्रुवभूतगणांस्त्ववधीत सत्यजितशखः। चतुर्थ उत्तम भ्राता मनुर्नाम्ना च तामसः। पृथुर्ख्यातिर्नरः केतुर् इत्याद्यः दश तत्सुताः। सत्यका हरयो वीरा देवा श्रीशिखेश्वरः। ज्योतिर्धामादयः सप्त ऋषयस्तामसयन्तरः। देवा वै धृतयो नाम विद्रेते स्तनया नृप। नष्टाः कालेन यैर्वेद्या विद्रितास्वेन तेजसा। तत्रापि यज्ञे भगवान् हिरण्यां हरिमेधसा। हरिरित्याहृतो येन गजेन्द्रो मोचितो गृहात्। राजोवाच बादरायण एतत्ते श्रोतुमिच्छामहे वयं। हरिर्यथा गजपतिं ग्रस्तममुमोचत। तत्कथा सुमहत्पुण्यं धन्यं स्वस्तेनं शुभम्। यत्र यत्रोत्तमश्लोको भगवान् गीयते हरिः। सूतुवाच परीक्षितैवं स तु बादरायणे। प्रायोपविष्टेन कथासु चोदिता। उवाच विप्रा प्रतिनन्द्य पार्थिवं। मुदा मुनीनां सदस्य शृण्वताम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे मन्वन्तर अनुचरिते प्रथमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ द्वितीयोऽध्यायः। श्रीशुकुवाच आसीद् गिरिवरो राजन्स्त्रिकूट इति विश्रुतः। क्षीरोदेनावृतः श्रीमान् योजनायुतमूर्च्छिता। तावता विस्तृता पर्यक्स्त्रिभिः शृङ्गैः पयोनिधं। दिशः खं रोचयन्नास्ते रौप्याय सहिरण्मये। अन्यैश्च ककुभः सर्वा रत्नधातु विचित्रितैः। नानाधूम्रलता गुल्मैर्निर्घोषैर्निर्झराम्बसाम्। सा चावनिज्यमानिघ्नं समन्तात् पयोर्मुभिः। करोति श्यामलां भूमिं हरिन्मर्कतास्मभिः। सिद्धचारणगन्धर्वविद्याधरमहोरगैः। किन्नरैरप्सरोभिश्च क्रीडद्भिर्जुष्टकन्धराः। यत्र सङ्गीतसन्नादैर्नदद्गुहुमर्षया। अभिगर्जन्ति हरयः श्लाघिनः परशङ्कयः। नानारण्यपशुप्रातसङ्कुलद्रोण्यलङ्कृताः।
चित्रद्रुमसुरोद्यान कलकण्ठविहङ्गमः सरित्सरोभिर्क्षोदैः पुलिनैर्मणिवालुकैः देवस्त्रिमज्जनामोदरसौरभाम्बुनिलैर्युतः तस्य द्रोण्यां भगतो वरुणस्य महात्मना उद्यानं ऋत्मन्नाम आक्रीडं सूर्योषितां सर्वतोऽलङ्कृतं दिव्यैर्नित्यं पुष्पफलद्रुमैः मन्दारैः पारिजातस्य पाटलाशोकचम्पकैः चूतैः प्रियालैः पनसैराम्रैराम्रातकैरभिः क्रमुर्कर्णालिकेरस्य खरबूजैर्बीजपूरकैः मधुकैः सालतालस्यैतमालैर्सनार्जुनैः अरिष्टोदम्बरप्लक्षैर्वटैर्किंसुकचन्दनैः पिचुन्दैः कोविदारैः सरलैः सुरदारुभिः द्राक्षेचूरम्भाजम्बूभिर्वदर्यक्षाभयामलैः बिल्वैः कपित्थैर्जम्भीरैर्वृतो वल्लातकादिभिः तस्मिन् सरासु विपुलं लसत्काञ्चनपङ्कजं कुमुदोत्पलकैलारशतपत्रसुयोर्जितं मतषट्पदनिर्घुष्टं सङ्कुन्तस्य कलस्वनैः हंसकारण्यवाकिरणं चक्रावैः सारसैरपि जलकुक्कुटकोयष्टिद्यात्युकूलकूजितं मत्स्यकच्छपसञ्चारचलत्पद्मरजपयः कदम्बवेतसनलनीवपमञ्जुलकैर्वृतं कुन्दैः कुरबकाशोकैः शिरीषैः कुटजेङ्गुदैः कुब्जकैः स्वर्णयूथिभिर्नागपुन्नागजातिभिः मल्लिकाशतपत्रैश्च माधवीजालकादिभिः शोभितं तीर्जैश्चान्यैर्नित्ययुतभिर्लं द्रुमैः तत्रैकदा तद्गिरिकाननाश्रया करेणुभिर्वारणयूथपश्चरन् सकण्करान् कीचकवेणुवेत्रवद्विशालगुल्मं प्ररुजन् वनस्पतीन् यद्गन्धमात्राधरयो गजेन्द्रा व्याघ्रादयो व्यालमृगासखङ्गाः महोरगाश्चापि भयाद्रमन्ति सगौरकृष्णः सर्वाश्चर्मयः वृकावराः महिषर्शल्या गोपुक्षशाला वृकमर्कटास्य अन्यत्र क्षुद्रा हरिणाशसादयः शरन्ति भीता यदनुग्रहेण सघर्मतप्तः करभिः करेणुभिर्वृतो मदच्युतकलभैरनुद्रुतः गिरिं गरिम्णापरितः प्रकम्पयन् निसेव्यमाणो अलिकुलैर्मदासनैः सरोरनीलं पङ्कजरेणुरूषितं जिघ्रन्विदूरान् मदविवलेक्षणा वृद्धा स्वयूथेन त्रसार्दितेन तत् सरोवराभ्यासमथागमद्रुतं विगाय तस्मिन् वृतां निर्मलं हेमारविन्दोत्पलरेणुवासितं पपौ निकामं निजपुष्करोद्धृत मामातमध्ये स्नपयं गतक्लमा स्वपुष्करेणोद्धृतशीकराम्बुभिः निर्पाययन् संस्त्रपयन्त्यथा गृणीकरेणुकलभाषु दुर्मदो नाचष्टकृक्षं कृपणो जमाया तं तत्र कश्चिन्नृपदैव चोदितो ग्राहो बलीयान् शरणैरुषा गृहीत यदृच्छयैवं व्यसनं गतो गजो यथा बलं सोऽतिबलो विचक्रमे तथा तुरं यूथपतिं करेणवो विकृष्यमाणं तरसा बलीयसा विचुक्रसुर्दीनिधयो परे गजाः पाश्रिर्
ऋणिग्रहास्तारयितुं न शासकन् न युग्मतोरेवमिभिन्द्रक्रयोर्विकर्षतोरन्तरतो बहिर्मिथा समासहस्रं व्यगमन् महीपते सप्राणयोश्चित्रमम संस्तामरा ततो गजेन्द्रस्य मनोबलोजसां कालेन दीर्घेण महानभूदव्यया प्रकृष्यमाणस्य जले वसीदितौ विपर्ययो भूतसकलं जलौकशा इत्थं गजेन्द्रः स यदापसङ्कटं प्राणस्य देही विवशो यदृच्छया आपारयन्नात्मविमोक्षणे चिरं दद्यामि मां बुद्धिमथाभ्यमप्यद्यत् नमामि मेघातयातुरां गजाः कुतः करिण्याः प्रभवन्ति मोचितं ग्राहेण पाशेन विधातुरावृतोऽप्यहं च तं यामि परम्परायणं या कश्चनेशो बलिनोऽन्तकोरगात् प्रचण्डवेगाद्विधावतो वृषम्भीतं प्रपन्नं परिपाति यद्वयान् मृत्युर्धावत्यरणं तमीमहि। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे मन्वन्तरानुवर्णने गजेन्द्रोपाख्याने द्वितीयोऽध्यायः। बोले वृन्दावन बिहारी लाल जी की जय। अथ तृतीयोऽध्यायः। श्रीशुकुवाच एवं विवसितो बुद्ध्या समाधाय मनोहृदि परमं जापं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्रोवाच ओम नमो भगवते तस्मै एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं यैदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयं भुवं या स्वात्मनीदं निजं माययार्पितं क्वचित् विभातं क्वच तत्तिरोहितम् अविद्रकं साक्षुभयं प्रदीक्षते सात्मूलोऽवतु मां परात्परः कालेन पञ्चतमितेषु कृतस्नो लोकेषु पालेषु च सर्वहेतेषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारे विराजते भुवना यस्य देवा ऋषया पदं विदुर्जन्तु पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्यनुक्रमणा समावतु दिदृक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनया सुसाधवा चरन्ते लोकव्रतमव्रणं वने भूतात्मभूतासुरहत्समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदेशैव वा तथापि लोकापसम्भवाय स्वमायया तायनुकालमृक्षति तस्मै नमः परेशाय ब्राह्मणेऽनन्तशक्तये अरूपायुरूपाय नमाश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृते नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्ते अखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमानाय महार्णवाय नमोपवर्गाय परायणाय गुणार्णच्छिन्नचिदुष्मपाय तक्षोभिस्फूर्जिते मानसाय नैष्कर्मभावेन विवर्जितागं स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय सुन्वासेन सर्वतनुभृन्मनसि प्रतीत प्रत्यगे भगवते व्रते नमस्ते
आत्मात्मशाब्दग्रहवित्तजनेषु शक्ते दुष्प्रापणाय गुणसंविवर्जिताय मुक्तात्मविस्मृते परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय। यं धर्मकामार्थविमुक्तकामा भजन्ते इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे यद्भ्रयो विमोक्षणम्। एकान्तिनो यस्य न क्वचिदनार्थं वाक्षन्ति ये वै भगवत्प्रपन्ना अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्ते आनन्दसमुद्रमग्नाः। तमक्षरं ब्रह्म परं परेशं व्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्मवितादिदूरम् अनन्तमाद्यं परिपूर्णमीढे। यस्य ब्रह्मादयो देवा वेदालोकाः सराचराः नामरूपविभेदेन फल्वज्ञा सकलया कृताः। यथार्चिसोऽग्ने सवितुर्गभस्तयो निर्यान्ति संयान्त्यसकृतसुरुचिषा तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनकानि शरीरसर्गाः। स वै न देवासुरमर्त्यतिर्यं न स्त्रीर्षण्डो न पुमान् न जन्तु नायं गुणा कर्म न सन्न शासन् निषेधशेषो जयतादशेषा जिजीवसेनाहमिमा युवा किमन्तर्बहिष्यावृतये वयोन्या। इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदं। योगरन्धितकर्माणो हृदयोगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं। नमो नमस्तुभ्यं शय्यवेगं शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदीन्द्रियाणामनवाप्तवर्त्मने। नायं वेदं स्वामात्मानं यच्छक्याहं धिया हतं तं दुरत्यमाहात्म्यं भगवन्तमितोऽस्म्यहं। श्रीशुकवाच एवं गजेन्द्रम् उपवर्णितं निर्विशेषं ब्रह्मादयो विविधलिङ्गविदाभिमानाः नयते यदोपसश्रीपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत्। तं तद्वदार्थम् उपलभ्य गन्निवासा स्रोतं निशम्यदिवजैषा सन्तुवद्भिः छन्दोमयेन गरुडेन संह्यमान चक्रायुधो अभ्युगमदासु यतो गजेन्द्रा सोऽन्तः सरस्योरुबलेन गृहीतयार्तो दृष्ट्वा गरुत्मतिहरिख उपात चक्रम् उत्क्षिप्य साम्भुजकरं गिरिमाह कृक्षा नारायणखिलगुरो भगवन् नमस्ते। तं बीजपीडितमजः सहसावतीर्यं सग्राहमासु सरसा कृपयोज्जहार ग्रहाद्विपाडितमुखादर्णगजेन्द्रं सम्पश्यता हरिर्मुमुच दुस्त्रियाणाम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे गजेन्द्रमोक्षणे तृतीयोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ चतुर्थोऽध्यायः। श्रीशुकवाच तदा देवर्षि गन्धर्वा ब्रह्मेशान पुरोगमाः मुमुचः कुसुमासारं ससन्तं कर्म तद्वरे नेन्दुर्दुन्दभयो दिव्या गन्धर्वानो ननुरुतुर्जगुः ऋषयश्चारणा सिद्धा तुष्टवः पुरुषोत्तमं यो वसो ग्राहसै वै सद्यं परमाचार्यं रूपधृक् मुक्तो देवलशापेन भूर्गन्धर्वसत्तमा प्रणम्य शिरसाधीशमुत्तम श्लोकम् अव्ययम् अगायत् यशोधामो कीर्तयन् गुणसत्कथं सोऽनुकम्पिते सेन परिक्रम्य प्रणम्य तम्
लोकस्य पश्यतो लोकं समगानमुक्तकुल्बिषा गजेन्द्रो भगवतस्पर्शाद् विमुक्तो अज्ञानबन्धनात् प्राप्तो भगवतो रूपं पीतवासा चतुर्भुजा स वै पूर्वमभूद् राजा पाण्ड्यो द्रविडसत्तमः इन्द्रदुम्न इति ख्यातो विष्णुर्व्रतपरायणः स एकदाराधनकालात्मानं गृहीतमौनं व्रतीश्वरं हरिं जटाधरस्तापसाप्लुतच्युतं समर्चयामास कुलाचलाश्रमा यदक्षया तत्र महायशः मुनिसमागमक्षिस्य गणैः परिसृता तं वीक्ष्य तूष्णीं कृतारुणादिकं रहस्योपासीन वृषिशुकोपः तस्याइमं शापमदाद साधुरयं दुरात्मा कृतबुद्धिरद्य विप्रावमन्ताभिशतां तमोन्धं यथा गजास्तब्धमति स एव श्रीशुकुवाच एवं सप्त्वागतो सदस्तो भगवान्यर्पसानुगा इन्द्रद्रुम्नोऽपि राजवसिष्ठं तदुपधारयन् आपन्नाकौञ्जरीयोनिम् आत्मस्मृतिर्विनाशिनीं हर्यर्शनानुभावेन यद् गजत्वेऽपनुस्मृतिः एवं विमोक्ष गजयूथम् अर्जुनाभस्तेनापि पार्षदगतिं गमितेन युक्ता गन्धर्वसिद्धविबुधैरुपगीयमान करमाद्भुतं स्वभवनं गरुडासनोगात् एतन्महाराज तवेरितो मया कृष्णानुभावो गजराजमोक्षणं स्वर्गं यशस्यं कलिकल्मषापहं दुःस्वप्ननाशं कुर्वशृण्वतां यथानुकीर्तयन्नेतक्षयस्कामा द्विजातयः सुषया प्रातरुत्थाय दुःस्वप्नानुपशान्तये इदमाह हरिप्रीतो गजेन्द्रं पुरुषोत्तमः शृण्वतां सर्वभूतानां सर्वभूतमयो विभुः श्रीभगवानुवाच ये मां त्वां चासरश्चेदं गिरिकन्दरकाननं वेत्रकीचकवेणूनां गुलमानि सुरपादपान् शृङ्गाणिमानि धिष्णानि ब्रह्मणो मे शिवस्य च क्षीरोदं मे प्रियं धामं श्वेतदीपं च भास्वरं श्रीवत्सं कौस्तुभं मालां गदां कौमुदिकीममं सुदर्शनं पाञ्चजन्यं सुपर्णं पतगेश्वरं शेषं च मत्कलां सूक्ष्मां श्रियं देवीं मदाश्रयां ब्राह्मणं नारदं ऋषिं भवं प्रह्लादमेव च मत्स्यकूर्मं वराहाद्यैरवतारे कृतानि मे कर्माण्यन्त्यपुण्यानि सूर्यं सोमं हुतासनं प्रणवं सत्यमव्यक्तं गोविप्राणधर्मव्ययं दाक्षिणायनिधर्मपत्नी सोमकस्योपयोरपि गंगां सरस्वतीं नन्दां कालिन्दीं शीतवारणं ध्रुवं ब्रह्म ऋषीन् सप्तकुण्डश्लोकांश मानवान् उत्थाय पररात्रान्ते प्रयताः सुसमाहिताः ईश्वरन्ति मम रूपाणि मुञ्चते येन सोऽखिलात् ये मां स्तुवन्तेनाङ्गं प्रतिबुध्य निशात्ये तेषां प्राणात् ये चाहं ददामि विमलां मतिं श्रीशुकुवाच इत्यादिश्य श्रीकेशप्रद्माये जलजोत्तमं हर्षयन् विबुधानीकम् आरुरोह खगाधिपम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे गजेन्द्रमोक्षण नाम चतुर्थोऽध्यायः। बोली वृंदावन बिहारी लाल जी की जय। अथ पंचमोऽध्यायः। श्रीशुकुवाच राजन्विद्यमेतं ते हरिर्कर्माघनाशनं गजेन्द्रमोक्षणं पुण्यं रैवन्तं त्वदन्तरं शृणु। पंचमो रैवतो नाम मनुस्तामसोदरा बलिविन्ध्यादयस्तस्य सुता अर्जुनपूर्वका
विभुरिन्दासुरगणः राजन् भूतरयादयः हिरण्यरोमा वेदशिरा ऊर्ध्वभावादयो द्विजाः पत्नी विकुण्ठा शुभ्रस्य वैकुण्ठे सुरसत्तमैः तयोः सकलया यज्ञे वैकुण्ठो भगवान् स्वयं वैकुण्ठा कल्पितो येन लोको लोकनमस्कृतः रमया परार्थमानेन देवा तत्प्रियकाम्यया तस्यानुभावं कथितो गुणाश्च परमोदया भौमान् रेणुंस विषेमेयो विष्णोर्वर्णयेद् गुणान् षष्ठस्य चक्षुषा पुत्रश्च चाक्षुषो नाम वै मनुः पूर्वपुरुषसुद्युम्नं प्रमुखाश्चाक्षुषात्मजाः इन्द्रो मन्त्रद्रुमस्तत्र देवा आप्यादयो गणाः मुनयस्तत्र वैराजन् विस्मद्वीरकादयः तत्रापि देवा सम्भूत्या वैराजस्याभवत्सुतः अजितो नाम भगवानंसेन जगतः पतिः पयोधियेन निर्मथ्य सुराणां साधिता सुधा ब्रह्ममाणोऽम्भसि धृतः कूर्मरूपेण मन्दरा राजोवाच यथा भगवता ब्रह्मन्मथिता क्षीरसागरा यदर्थं वा यदश्चाद्रिं दधारामुच्चरात्मना यथामृतं सुरैः प्राप्तं किं चान्याद्भवत् तथा एतद्भगवतः कर्म वदस्य परमम् अद्भुतं त्वया सङ्कथ्यमानेन महिम्नां सात्वतां पते नाति तृप्यति मे चित्तं सुचिरं तापतापितं श्रुत्वाच सम्पृष्टो भगवानेवं द्वैपायनसुतो द्विजाः अभिनन्द्यं हरे वीर्यम् अभ्याचष्टुं प्रचक्रमे श्रीशुकुवाच यथा युद्धे असुरैर्देवा बाध्यमाना सीतायुधैः गता सबो निपतिता नोत्तिष्ठेरन्स्म भूयसः यथा दुर्वाससा शापात्सेन्द्रालोकास्त्रयो नृप निःश्रीकांश्चाभवंस्तत्र निसुरिज्यादयः क्रिया निशाम्यैतत् सुरगणा महेन्द्रवरुणादयः नाद्यगच्छन् स्वयं मैत्रन् मन्त्रयन्तो विनिश्चयं ततो ब्रह्मसभां जग्मुर्मेरुर्मूर्धनिं सर्वसा सर्वं विज्ञापयाच्युक्नु प्रणता परमेष्ठिने सा विलोकेन्द्रियवाव्यादीन् निसत्त्वाग्निविद्गतप्रभान् लोकान् मङ्गलप्रायान् सुरान् यथा विभो समाहितेन मनसा संस्मरन् पुरुषं परम् उवाचोत्फुल्लवदनो देवांस भगवान् परः अहं भवो यूयमथो असुरादयो मनुष्यतिर्यद्रुमधर्मजातयः यस्मावतारन् सकला विसर्जिता व्रजां सर्वे शरणं तमव्ययम् न यस्य बद्ध्यो न च रक्षणीयो नोपेक्षणीयादरणीयपक्षा अथापसर्गस्थितिसंयमार्थं धत्ते रजसत्वतमांसि काले अयं च तस्ते स्थितिपालनक्षणा सत्त्वं रुषाणस्य भवाय देहिनां तस्माद्व्रजामः शरणं जगद्गुरुं स्वानां समुधास्यति संसुरप्रियः श्रीशुकुवाच इत्याभास्य सुरान्वेदः सह दैवरिरेन्दम अजितस्य पदं साक्षात् जगाम तमसः परं तत्रादृष्टस्वरूपाय श्रुतपूर्वाय वै विभो स्तुतिमब्रूत दैवीभिर्गीभिर्स्त्वहितेन्द्रिया ब्रह्मोवाच अविक्रयं सत्यमनन्तमाद्यं गुहाशयं निष्कलमं पृथक्क्रयं मनोऽग्रयानं वचसा निरुक्तं नमामहे देववरं वरेण्यम् विपश्चितं प्राणमनोधियात्मना
मर्थीन्द्रियाभासमिन्द्रियव्रणं छायातपौ यत्र न गृध्यपक्षौ तमक्षरं कं त्रियुगं व्रजामहे अजस्य चक्रं त्वजैर्यमाणं मनोमयं पञ्चदशारुमासु तृणाभिविद्युचलमष्टनेमिर्यदक्षमाहुस्तमृतं प्रपद्ये य एकवर्णं तं सः परन्तं दलोकमव्यक्तमनन्तपारम् आसञ्चकारोपसुपर्णमेनम् उपासते योगरतेन धीरा न यस्य कस्यातितीर्थतिर्मायां यया जनो मुह्यन्ते वेदनार्थं तं निर्जितात्मात्मगुणं परेशं नमामि भूतेषु समं चरन्तम् इमे वयं यत्प्रिययैव तन्वा सत्त्वेन सृष्ट्वा बहिरन्तराभिः गतिं न सूक्ष्मां रसयस्य विद्महे कुतोऽसुराद्या इतरप्रधाना पादौ महीयं सुकृतैव यस्य चतुर्विधो यत्त्रिभूतसर्गा स वै महापुरुष आत्मतन्त्रा प्रसीदतां ब्रह्ममहाविभूति अभस्तु यद्रेत उदार्यवीर्यं सिद्ध्यन्ति जीवन्त्युतिवर्धमाना लोकास्त्रयोथाखिललोकपाला प्रसीदतां ब्रह्ममहाविभूतिः सोमं मनो यस्य समामनन्तीं दिवौकसां वै बलमन्धयायुः ईशो नगानां प्रजनं प्रजानां प्रसीदतां न स महाविभूतिः अग्निर्मुखं यस्य तुजादवेदा जाता क्रियाकाण्डनिमित्तजन्मा अन्तः समुद्रे अनुपञ्च्य स्वधातून् प्रसीदतां न स महाविभूतिः यचक्षुरासीत् तरणिर्देवयानं त्रयीमयो ब्रह्मणेशधिष्णं द्वारं च मुक्तेरमृतं च मृत्युः प्रसीदतां न स महाविभूतिः प्राणाद्भूत यस्य चराचराणां प्राणासहो बलमोजस्य वायुः अन्वास्म सम्राजमिवानुगावयं प्रसीदतां न स महाविभूतिः स्रोतादिदिशो यस्य हृदस्य खानिः प्रजज्ञिरेकं पुरुषस्य नाभ्या प्राणेन्द्रियात्मा सुशरीरकेतं प्रसीदतां न स महाविभूतिः बलान् महेन्द्र स्त्रिदशा प्रसादान्मयो गिरीशो धिषणाद्विरिञ्चिः घेभ्यस्य छन्दास् यशयो मीढतः का प्रसीदतां न सा महाविभूतिः श्रीवक्षसा पितरश्चाययासन् धर्मस्तनादितरपृष्ठतो भूतदौर्यस्य शिष्णोरप्सरसो विहारात् प्रसीदतां न स महाविभूतिः विप्रो मुखं ब्रह्म च यस्य गुह्यं राजन्ययासीद् भुजयोर्बलं च ओर्विडोजो अङ्घ्रिर्वेदशूद्रौ प्रसीदतां न स महाविभूतिः लोभोदरात् प्रीतिरुपर्भूदुत्तीर्णस्तापसव्यास्पर्शेन कामः भ्रूयोर्यमपक्षमभवस्तु कालः प्रसीदतां न स महाविभूतिः द्रव्यं वयः कर्म गुणान् विशेषं यद्योगमायाविहितान् वदन्ति यद् दुर्विभाव्यं प्रबुधापबाधं प्रसीदतां न स महाविभूतिः नमोऽस्तु तस्मा उपशान्तशक्तये स्वराज्यलाभ प्रतिपूरितात्मने गुणेषु मायारचितेषु वृत्तिभिर्न संजमानाय नभस्वदूतये सत्वं नु दर्शयात्मानमस्मत्कर्णगोचरं प्रपन्नानां दिदृक्षूणां सस्मितं ते मुखाम्बुजम्
तैस्तैस्वेच्छाधृतैरूपैः काले काले स्वयं विभो कर्मं दुर्विरसां यन्नो भगवांस्तत्करोति क्लेशभूर्यल्पसाराणि कर्माणि विफलानि वा देहिनां विषयार्तानां न तथैर्वार्पितं त्वयि नावहं कर्म कल्पोऽपि विफलायेश्वरार्पिता कल्पते पुरुषस्यैष सायात्मा दयितो हितः यथा स्कन्धशाखानां तरोर्मूलावसेचनम् एवं आराधनं विष्णोर्सर्वेषामात्मनस्य हि नमस्तुभ्यमनन्ताय दुर्वृत्तर्क्यायात्मकर्मणे निर्गुणाय गुणेशाय सत्त्वस्थाय च साम्प्रतम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमथने पंचमो अध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ षष्ठो अध्यायः। श्री शुक उवाच एवं स्तुता सुरगणैर्भगवान् हरिरीश्वरा तेषामाविर्भूत राजन् सहस्रार्कोदये द्युतिः तेनैव मासा सर्वे देवा प्रतिहते क्षणा नापश्यङ्कं दिशं शोणिमात्मानं चकुतो विभुं पिरिञ्चो भगवान् दृष्ट्वा सः सर्वेण तां तनुं स्वक्षां मकरश्यामां कञ्जगर्भारूढेक्षणां तप्तहेमावदातेन लसत्कौशेयवाससा प्रसन्नचारु सर्वाङ्गी सुमुखीं सुन्दरभ्रुवं महामणिकिरीटेन केयूराभ्यां च भूषितां कर्णाभरणनिर्भात कपोलश्रीमुखाम्बुजां काञ्चीकलापवलयहारनूपुरशोभितां कौस्तुभाभरणं लक्ष्मीं बिभ्रतीं वनमालिनां सुदर्शनादिभिः स्वाश्रयमूर्तिं मद्भिरूपासितां तुष्टावद्रेव प्रवरास सर्वा पुरुषं परं सर्वामरगणैर्साकं सर्वाङ्गैरवनिं गतै ब्रह्मोवाच अजातजन्मस्थितिसंयमाया गुणाय निर्माणसुखार्णवाय अळोरणीमग्ने परिगण्यधाम्ने महानुभावाय नमो नमस्ते रूपं तवैतत्पुरुषरसभेज्यं श्रयोवर्तिभिर्वैर्दिकतान्त्रिकेण योगेन धाता सानस्त्रिलोकान् पश्यामस्सिन्नु विश्वमूर्तौ त्वयग्रयासि त्वयि मध्ययासि त्वयन्तयासीदात्मतन्त्रे त्वमादिरन्तो जगतोऽस्य मध्यं घटस्य मृतस्नेव परः परस्मात् त्वं माया स्मृताश्रया स्वेदं निर्माय विश्वं तदनु प्रविष्टा पश्यन्ति युक्ता मनसा मनीषिणो गुणव्यवाये अपि गुणं विपश्चिता यथाग्निमेधस्य मृतं च गोषु भुवनम् अम्बुद्यमने च वृत्तिं योगैर्मनुष्या अधीयन्ते हि त्वां गुणेश बुद्ध्या कवयो वदन्ति तं त्वावयं नाथ सुमज्जिहानं सरोजना भाति चिरे चितार्थम् दृष्ट्वा गता निर्मितमद्य सर्वे गजादवार्ता इव गाङ्गम्बा सतं विदत्स्वाखिललोकपाला वयं यथार्थास्तव पादमूलम् समागतास्ते बहिरन्तरात्मन् किं वा निविज्ञापमसेक्षसाक्षिणा अहं गिरित्रस्य सुरादयो ये दक्षादयोऽग्नेरिव केतवस्ते किं वा विदामेश पृथग्विभाता विधत्स्व सम्नो द्विजदेवमन्त्रं श्रीशुकुवाच एवं विरिञ्चादिविरीडितस्तद्विज्ञाय तेषां हृदयं तथैव जगातजीमूतगभीरया गिरा बन्धाञ्जलिं संवृतसर्वकारान् एक एवेश्वर तस्मिन् सुरकार्ये सुरेश्वरा
विहर्तु कामस्तानाः समुद्रो न मथनादिभिः। श्रीभगवानुवाच अन्तर्ब्रह्मन्नहो शम्भो हे देवा मम भासितं शृणुता वहिता सर्वे श्रेयो वा स्याद् यथा सुराः यातदानवै दैत्यैस्तावद् सन्धिर्विधीयताम् कालेनानुगृहीतस्तैर्यावद् भो भवात्मना अर्योऽपि सन्देहः सति कार्यार्थगौरवे अहिंसकवद् देवार्थस्य पदवीं गतैः अमृतोत्पादने यत्नः क्रियतां विलम्बितं यस्य पीतस्य वै जन्तुर्मृत्युर्ग्रस्तो अमरो भवेत् क्षिप्त्वा क्षीरौ दधौ सर्वाभिरुत्तृणलतौषधी मन्थारं मन्दरं कृत्वा नेत्रं कृत्वा तु वासुकिं सहायेन मया देवा निर्मन्थध्वमतन्त्रिताः क्लेशभाजो भविष्यन्ति दैत्या यूयं फलग्रहाः यूयं तदनुमोदध्वं जक्षिन्त्यसुरासुराः न सरम्भेण सिद्ध्यन्ति सर्वेऽर्थाय सान्त्वया यथा न भेतव्यं कालकूटाद् विषाञ्जलधिसम्भवात् लोभाकार्यो नवो जातु रोषा कामस्तु वस्तुषु। श्रीशुकवाच इति देवन् समादिश्य भगवान् पुरुषोत्तमः तेषामन्तर्ददे राजन् स्वच्छन्दगतिरीश्वरा अथ तस्मै भगवते नमस्कृत्य पितामह पवञ्च जग्मतु स्वं धामोपेयुर्बलिं सुराः दृष्ट्वा रीनप्य संयत्तान् जातक्षोभान् स्वनायकान् न्यसेददैत्यराट् श्लोक्या सन्धिविग्रहकालवित् ते वैरोचे निवासीनं गुप्तं चासुरयूथपैः श्रिया परमयाजुष्टं जिताशेषम् उपागमन् महेन्द्रश्लक्ष्णया वाचा सान्त्वयित्वा महामतिः अभ्यभाषत् तत्सर्वं शिक्षितं पुरुषोत्तमात् तदरोचत दैत्यस्य तत्रान्ये असुराधिपः संवरो वरिष्ठनेमिश्च ये च त्रिपुरवासिनः ततो देवासुरा कृत्वा संविदं कृतसौहृदाः उद्यमं परमं चक्रुर्मृतार्थे परन्तप ततस्ते मन्दरगिरिमोजसोत्पाट्य दुर्मदाः नदन्त उदधिं निन्युः सक्ताः परिगवाहवः दुरावारोद्भवश्रान्तास्रक्वैरोचनादयः अपारयन्तस्त्वं वोढुं विवसा विजहुपति निपतंस गिरिस्तत्र बहूनं मर्दानवान् चूर्णयामास महता भारेण कनकाचला तांस्तथा भग्नमनसो भग्नं बाहुरुकन्धरान् विज्ञाय भगवान् तत्र बभूव गरुणध्वजा गिरिपातविनिपिष्टान् विलोक्यामृदानवान् ईक्षया जीवयामास निर्जरान् तृणान् यथा गिरिं चारोप्य करुणे हस्तैनैकेन लीलया आरुह्य प्रयाबब्धिं सुरासुरगणैर्वृता अवरोप्य गिरिं स्कन्धात् सुपर्णः वत्पतताम्बरः ययौ जलान्त उत्सृज्य हरिणा स विसर्जितः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमथने मंदराचलानयनं नाम षष्ठोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ सप्तमोऽध्यायः। श्रीशुकुवाच ते नागराजमामन्त्रफलभागेन वासुकिं परिवीय गिरौ तस्मिन् नेत्रमब्धिमुदान्विताः आरेभिरेषु संयन्ता अमृतार्थं कुरुद्वः हरिपुरस्ताद् गृहे पूर्वं देवास्ततो भवन्
तेन क्षन् दैत्यपतयो महापुरुषश्रेष्ठितं न गृहीणो वयं पुक्ष महेरङ्गममङ्गलं स्वाध्याया श्रुतिसम्पन्या प्रख्याता जन्मकर्मभिः इति तूष्णीं स्थितान् दैत्यान् विलोक्य पुरुषोत्तमः स्मयमानो विसृज्याग्रं पुच्छं जग्रासामरा कृतस्थानं विभागास्त एवं कश्यपनन्दनः ममन्तु परमायत्तामृतार्थं पयोनिधं मध्यमाने अर्णवेशो दृढाधारो यपो अविशत् ध्रियमाणोऽपि बलभिर्गौरवार्थपाणुनन्दनः तेषु निर्णिमनसा परिम्लानमुखश्रिया आसन् स्वपौरुषे नष्टे दैवेनातिबलीयसा विलोक्य विघ्नेशविधिं तदेश्वरो दुरन्तिवीर्यो अभितथा विसन्धि कृत्वा वपुः काक्षपमद्भुतं महत्प्रविश्य तोयं गिरमुज्जहार तमुत्थितं वीक्ष्य कुलाचलं पुनः समुत्थिता निर्मथितं सुरासुरा दधार पृष्ठेन सलक्ष्य योजनप्रस्तारिणः दीप इवापरो महान् सुरासुरेन्द्रैर्भुजवीर्यवेपितं परिभ्रमन्तं गिरिमङ्गपृष्ठिता बिभ्रत् तदा वर्तनमादिकक्षपो मेने अनङ्गडयूनमप्रमेया तथा सुराना विशदासुरेण रूपेण तेषां बलवीर्यवीर्यन् उद्दीपयन् देवगणाश विष्णुर्दैवेन नागेन्द्रमधुबोधरूपा उपर्यगेन्द्रं गिरिराडिवान्यम् आक्रम्य हस्तेन सहस्रबाहु तस्थौ दिवि ब्रह्मभवेन्द्रमुख्यैरभिष्ट उद्भवरविष्टदिशुमनोभिहृष्टा उपर्यधश्चात्मनि गोत्रनेत्रयो परेण ते प्राविशिता समेधिता ममन्थुर्बुद्धिं तरसा मदोत्कटा महादृढा शोभितनकृचक्रम् अहीन्द्रसाहस्तिकठोरदृङ्मुखश्वासाग्निधूमा हतवर्चसो सुरा पौलोमकालेयवलिल्वलादयोर्दवाग्निदग्धा सरला इवाभवन् देवांस्तक्ष्वासशिखाहत्प्रभान् धूमाम्बरस्रगवरकञ्चुकाननान् समभ्यवर्षन् भगवन् वद्वशा घनावौ समुद्रोमिरुपगूढवायवः मध्यमाना तथा सिन्धुर्देवासुरवरूथपैः यदा सुधा न जायेत निर्मन्मन्था जिता स्वयं मेघश्यामा कनकपरधिर्कर्णविद्युन्मूर्धिन्भ्राजद्विलुलिचितकचा स्रग्धरो रक्तनेत्रा जैतर्भोर्विर्जगद्भयद्वन्द्वैर्शोकं गृहीत्वा मन्थन्मन्थना प्रतिगिरिवाशोभताथो दृढादृधि निर्मथ्यमानादुदरद्धेशबुद्विषं महोल्वणं मग्रतः सम्भ्रातमीनोन्मकरा हि कच्छपात्तिमिद्विप्रग्राहतिमिङ्गिलाकुलात् तदुग्रवेगं दिशि देशुपर्यधो विसर्पद उत्सर्पदसह्यं प्रतिभीता प्रजा दुद्रुवरुङ्गस्वेश्वरा अरक्ष्यमाणा शरणं सदाशिवं विलोक्य तं देववरं त्रिलोक्या भवाय देव्याभिमतं मुनीनामासीनमद्रावपवर्गहेतुस्तपोजुषाणं स्तुतविप्रणेमु प्रजापतयाऊचु देवदेव महादेव भूतात्मन् भूतभामन् त्राहिना शरणापन्ना त्रैलोक्यदहनाद्विषात् त्वमेकः सर्वजगत ईश्वरो बन्धमोक्षयो तं त्वामर्चन्ति कुशलाः प्रपन्नार्तिहरं गुरुं गुणमयां
त्यास्य सर्गे स्थितप्यपयान् विभो धत्से यथा श्रुतिभ्रूमन् ब्रह्म विष्णु शिवाभिधाम् त्वब्रह्म परमं गुह्यं सद्भावना नानाशक्तिभिराभातस्त्वमात्मा जगदीश्वरा त्वं शब्दयोर्निर्जगदादिरात्मा प्राणेन्द्रियद्रव्यगुणस्वभावः कालः क्रतुः सत्यमृतं च धर्मस्त्वयक्षरं यत् त्रिविधात्मनन्ति अग्निर्मुखं तेऽखिलदेवतात्मा क्षितिं विदुर्लोकभवान् विपङ्कजं कालं गतिं तेऽखिलदेवतात्मनो दिशश्च कर्णौ रसनं जलेशम् नाभिर्नमस्ते श्वसनं नभस्वान् सूर्यंस चक्षुषि जलम् अस्मरेता परावरात्मा शरणयं तवात्मा सोमो मनोदौर्भगवक्षिरस्ते कुक्षिः समुद्रा गिरयोस्ति संज्ञा रोमाणि सर्वौषधिविरुधस्ते छन्दांसि साक्षात् तव सप्तधातवस्त्रयीमयात्मन् हृदयं सर्वधर्मा मुखानि पञ्चोपनिषदस्तवेश यस्त्रिदष्टोत्तरमन्त्रवर्गा यदतक्षिवाक्यं परमार्थतत्त्वं देवः स्वयं ज्योतिरवतिस्थितस्ते छायं तद्धर्मोर्मिषयैर्विसर्गो नेतत्रयं सत्त्वरजस्तमांसि साख्यात्मनं शास्त्रकृतस्तवेक्षा छन्दोमयं देवऋषिः पुराणः न ते गिरित्राखिललोकपालविरिञ्च वैकुण्ठसुरेन्द्रगम्यं ज्योतिः परं यत् रजस्तमश्च सत्त्वं न यद् ब्रह्मनिरस्तभेदं कामाध्वरतिर्पुरकालगराद्यनेकं मुद्भूतध्रुवाशपत्तयास्तु येन तत्ते यस्वन्तकालैदमात्मन कृतं स्वनेत्रं बहिस्फुलिङ्गशिखया भसितं न वेद ये त्वात्मराम गुरुभिर्हृदि चिन्तिताग्भिः द्वन्द्वं चरन्तं मया तपसाब्धितप्तं कथन्तमुग्रपरसं निरस्तं श्मशाने तेनूनं मूर्तिं विदस्त्वं ह्यातलज्जात् तत्तस्य ते सदसतो परतः परस्येणाञ्जास्वरूपगमने प्रभवन्ति भूम्ना ब्रह्मादया किमुत संस्तवने वयं तु तत्सर्गसर्गविषया अपि शक्तिमात्रम् एतत्परं प्रपश्यामो न परं ते महेश्वर मृडनाय हि लोकस्य व्यस्तितेस्तव्यक्तकर्मणा श्रीशुकुवाच तद्वीक्ष्य व्यसनं तासां कृपया वृषपीडिता सर्वभूतसृहद्देव इदमाह सतीं प्रियां शिववाच अहो बत भवान्येतत् प्रजानामुपस्य वैशसं क्षीरोदमधनोद्भूतात् कालकूटादुपस्थितम् आसां प्राणपरीप्सूनां विधेयम् अभयं हि मे एतावानि प्रभोरर्थो यद्दीनपरिपालनं प्राणैस्वै प्राणिनः पान्ति साधवाषणभङ्गुरैः बद्धवैरेषु भूतेषु मोहिते स्वात्ममायया पुंसा कृपयतो भद्रे सर्वात्मा प्रीयते हरि प्रीते हरो भगवती प्रियं सचराचरा तस्मादिदं गरं भुञ्जे प्रजानां स्वस्तिरस्तु मे श्रीशुकुवाच एवमामन्त्र भगवान् भवानीं विश्वभावना तद्विषं जग्तुमारेभे प्रभावाज्ञानमोदत तथा करतलीकृत्य व्याबिहालाहलं विषम् अवक्षयन् महादेवः कृपया भूतभावना तस्यापि दर्शयामास स्ववीर्यं जलकल्मषः यच्चकार गले नीलं तच्च साधुर्विभूषणं तप्यन्ते लोकतापेन साधवा प्रायसो जनाः परमाराधनं तद्भिः पुरस्यास्याखिलात्मनः
सम्यकर्म तच्छम्भोर्देवदेवस्य मीढुषा प्रजादाक्षायणी ब्रह्मा वैकुण्ठस्थ संसशिरे प्रस्कन्नं पिबता पाणिर्यत् किञ्चिद् स्म तत् वृश्चिका हि विसौ सद्यो दन्दशूकास्य ये परे। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमथने सप्तमोऽध्यायः। बोले वृंदावन बिहारी लाल की जय। अथ अष्टमोऽध्याय। श्री शुक उवाच पीते गरे व्रसाङ्केण प्रीतास्ते मरदानवाः मम न स्तुस्तरसा सिन्धुं हविर्विधानि ततोऽभवत् तामग्निहोत्री वृषयो जगृहुर्ब्रह्मवादिना यज्ञस्य देवयानस्य मेध्याय हविषेरप तथा उच्चैश्रवाणां हयो भूय चन्द्रपाण्डुरः तस्मिन् बलिः स्पृहा चक्रेणेन्द्रैश्वरशिक्षया ततैरावतो नाम वारणेन्द्रो विनिर्गतः दन्तैश्चतुर्भिः श्वेतान्द्रहरन् भगवतो महिं कौस्तुभाख्याम्भूतरत्नं पद्मरागो महोदधे तस्मिन् हरिस्पृहां चक्रे वक्षोऽलङ्करणे मणौ ततोऽभवत् पारिजातासुरलोकविभूषणं पूरयत्यर्थिनो योऽर्थे सस्वद्भुवि यथा भवान् ततश्चापरसरसो जाता निष्कण्ठया सुवाससः रमणया स्वर्गिणां वल्गुलगतिलीलावलोकनैः ततश्चाविर्भूत साक्षात् श्रीरमा भगवत्परा रज्जयन्ती दिशा कान्त्या विद्युत्सौदामिनी यथा तस्यां चक्रुस्पृहां सर्वे ससुरासुरमानवाः रूपौदार्यो वयोवर्णं महिमा क्षिप्तजे चेतसा तस्या सन्मानिन्ये महेन्द्रो महदद्भुतं मूर्तिमत्या सरिश्रेष्ठा हेमकुम्भैर्जलं शुचिः आविशेषनिका भूमिराहरत सकलौषधि गावा पञ्चपवित्राणि वसन्तो मधुमाधवौ रसया कल्पयान् शक्नुरभिषेकं यथाविधि जगुर्भद्राणि गन्धर्वा नट्यस्य न नृतुर्जगु मेघा मृदङ्गपडव मुरजानकगोमुखान् व्यनादयन् शङ्खवेणुवीणास्तुवलिनिस्वनान् ततो अभिशिशिशुर्देवीं श्रियं पद्मकरां सतीं दिग्भापूर्णकलशैः सूक्तवाक्यऋतुचेरितैः समुद्रः पीतकौशेयवाससी समुपाहरत् वरुणास्रजं वैजयन्ती मधुना मत्षट्पदां भूषणानि विचित्राणि विश्वकर्मा प्रजापति हारं सरस्वती पद्मजो नागास्य कुण्डले तथा कृतस्वस्य नोत्पलसृजं नदद्विरेफां परिगृहे पाणिना चचालवक्त्रं सुकपोलकुण्डलं स्रवीडहासं तदति सुशोभनम् स्तनद्वयं चात्रिकृशोदरी समं निरन्तनं चन्दनकुङ्कुमोक्षितं ततस्ततो नूपुरवल्लभसिञ्चितैः विसर्पति हेमलतेव सा बभौ विलोकयन्ती निर्वध्यमात्मना पदं ध्रुवं चाव्यभिचारि सद्गुणम् गन्धर्वयक्षासुरसिद्धचारणत्रयविष्टपेयादिषु नान्वविन्दत् नूनं तपो यस्य न मनो निजन्यो गानं क्वचित्तञ्च न सङ्गवर्जितं कश्चिन्महास्तस्य न काम निर्जया स ईश्वरं किं परतो व्यपाश्रयः धर्मं क्वचित्तत्र न भूतसौहृदं त्यागं क्वचित्तत्र न मुक्तिकारणं वीर्यं नपुंसो त्यजवेगनिष्कृतं न हि द्वितीयो गुणसङ्गवर्जिता क्वचिन्चिरायुर्निः शीलमङ्गलं
क्वचित्तदप्यसति न वेद्यमायुषा यत्रो भयं कुत्र च योऽप्यमङ्गला सुमङ्गला कश्चन काञ्चते हि माम् एवं विमृश्यास विचारि सद्गुणैर्वरं निजैकाश्रयताया गुणाश्रयम् वव्रेवरं सर्वगुणैरपेक्षितं रमामुकुन्दं निरपेक्षमीप्सितं तंस्यासदेशौ सतीं नवकञ्जमालां मादन्तमधुरत्वरुत्गिरोपगुष्टां तस्थौ निधाय निकटे तदुरास्वधाम सव्रीडहासविकसन्नयेन याता तस्य श्रियश्रीजगतो जनको जनन्या वक्षो निवासमकरोत् परमं विभूते श्रीस्वाप्रजा सकरुणेन दृढेक्षणेन यत्र स्थितैधयत साधिपतिस्त्रिलोकान् सङ्ख्यतुर्यमृदङ्गानां वादित्राणां प्रतुस्वनः देवानुगानां शस्त्रीणां नृत्यतां गायतां भूत ब्रह्मरुद्राङ्गिरो मुख्या सर्वे विश्वसृजो विभुम् ईडरे अभितै तथैर्मन्त्रस्तलिङ्गैः पुष्पवर्षिणः श्रिया विलोकिता देवा सप्रजापतयः प्रजा शिलादिगुणसम्पन्ना लेभिरे निर्वृत्तिः परां निसत्त्वालोलुपा राजन् निर्दोग्यागतत्रपाः यदा चोपेक्षिता लक्ष्म्या बभूर्दैत्यदानवाः अथासीद्वारुणी देवी कन्या कमललोचना असुरा जगृहस्तां वै हरेरेरनुमतेन ते अथो दधेर्मध्यमानात् काश्यपैरमृतार्थिभिः उदतिष्ठन् महाराज पुरुषः परमाद्भुता दीर्घपीवरदोरदण्डा कम्बुग्रीवरुणेक्षणा श्यामलस्तरुणास्रग्भिः सर्वाभरणभूषिता पीतवासा महोरस्का सुमष्टमणिकुण्डला स्निग्धिकुञ्चितकेशान्ता सुभगा सिंहविक्रमा अमृता पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवता साक्षात् विष्णोरंशास संभवा धन्वन्तरिर्ख्यातयायुर्वेदग्रीज्यभाग तमालोक्यासुरा सर्वे कलशं सामृतावृतं लिप्सन्ता सर्ववस्तूनि कलशं तरसाहरन् नीयमाने असुरस्तस्मिन् कलशे अमृतभाजने विषण्डमनुषो देवा हरिं शरणम् आययुः इति तदैन्यमालोक्य भगवान् भृत्यकामृकृत मा खिद्यथ मिथोऽर्थं वा साधयिष्ये स्वमायया मिताकलेर्भूतेषां तदर्थे तरसचेतसाम् अहं पूर्वं न त्वमिति प्रभो देवान् संभागमर्हन्ति ये तुल्यायाः हेतवा सत्रज्ञागैवै तस्मिन्नेष धर्मः सनातनः इति स्वानप्रत्ययेष धन्वे दैतेया जातमत्सराः दुर्बलाः प्रबलान् राजन् गृहीतकलशान् मुहुः एतस्मिन्नन्तरे विष्णुर्सर्वोपायविधीश्वरः योषिद्रूपमनिर्देश्यं दधार परमाद्भुतं प्रेक्षणीयोत्पलश्यामं सर्वावयसुन्दरं समानकर्मणाभरणं सुकपोलोनसाननं नवयौवननिर्वृतस्तनभारकृशोदरं मुखामोदानुरक्तालिङ्झङ्कारोद्विग्नलोचनं बिभ्रतस्वकेशभारणमालामुत्फुल्लमल्लिकां सुग्रीवकण्ठाभरणं सुभुजाङ्गदभूषितं विरजाम्बरसंवीतनितम्बद्वीपशोभया काञ्चया प्रविलसद्वल्गुचरणनुपूरं सव्रीडस्मितविक्षिप्तभ्रूविलासावलोकनैः
दैत्ययूथ पचेतेषु कामम् उद्दीपयन् मुहुः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे भगवन्मायोपलम्भनं नाम अष्टमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। बोले सियावर रामचंद्र जी की जय। उमापति महादेव की जय। अपने गुरु गोविंद देव महाराज की जय। जय सीताराम।